ओम श्री गणेशाय नमः। अथ श्री प्रदोषस्तोत्राष्टकम्। सत्यं ब्रवीमि परलोकहितं ब्रवीमि, सारं ब्रवीम्युपनिषदृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तोः, सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे, येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्, ते जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजां। नित्यं प्रवृद्धधनधान्यकलत्रपुत्र, सौभाग्यसम्पदधिकास्त इहेव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं, गौरीं निवेश्य कनकाचितरत्नपीठे। नृत्यं विधातुमभिवाञ्छति शोलपाणौ, देवाः प्रदोषसमये नु भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं ददत पद्मजास्, तालोन्निद्रिकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपुटैर्देवाः समन्तात् स्थिताः। सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिं। गन्धर्वयक्षपतगोरगसिद्धसाध्या, विद्याधरामरवराप्सरसां गणाश्च। येऽन्ये त्रिलोकनिलया सह भूतवर्गाः, प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः। अतः प्रदोषे शिव एक एव, पूज्योऽथ नान्ये हरिपद्मजाद्याः। तस्मिन् महेशे विधिनेज्यमाने, सर्वे प्रसीदन्ति सुरादिनाथः। एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः, प्रतिगृहैर्वयो निन्ये न दानाद्यः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी, तद्दोषपरिहारार्थं शरणां यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीमि, सारं ब्रवीम्युपनिषदृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तोः, सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे, येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्, ते जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजां। नित्यं प्रवृद्धधनधान्यकलत्रपुत्र, सौभाग्यसम्पदधिकास्त इहेव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं, गौरीं निवेश्य कनकाचितरत्नपीठे। नृत्यं विधातुमभिवाञ्छति शोलपाणौ, देवाः प्रदोषसमये नु भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं ददत पद्मजास्, तालोन्निद्रिकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपुटैर्देवाः समन्तात् स्थिताः। सेवन्ते तमनुप्रदोषसमये
देवं मृडानीपतिं गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुरादिनाथः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिगृहेर्वयो निन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटेर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसोऽङ्घ्रिसरोजपूजां नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहेव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शोलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं ददत पद्मजास्तालोन्निद्रिकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपुटेर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिम् गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुरादिनाथः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिगृहेर्वयो निन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटेर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य
कुर्वन्त्यनन्यमनसो घृसरोजपूजां नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहेव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शोलपाणौ देवाः प्रदोषसमये नुभजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं ददत पद्मजास्तालोन्निद्रिकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपुटेर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्षपतगोरगसिद्धसाध्या विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुरादिनाथः एष ते तनयः पूर्वा जनमनि ब्राह्मणोत्तमः प्रतिगृहेर्वयो निन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करं सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटेर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घृसरोजपूजां नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहेव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शोलपाणौ देवाः प्रदोषसमये नुभजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं ददत पद्मजास्तालोन्निद्रिकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपुटेर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्षपतगोरगसिद्धसाध्या विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुरादिनाथः एष ते तनयः पूर्वा जनमनि ब्राह्मणोत्तमः प्रतिगृहेर्वयो निन्ये
न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटेर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजां नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहेव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शोलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं ददत पद्मजास् तालोन्निद्रिकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपुटेर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिम् गन्धर्वयक्षपतगोरगसिद्धसाध्या विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुरादिनाथः एष ते तनयः पूर्वा जन्मनि ब्राह्मणोत्तमः प्रतिगृहेर्वयो निन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटेर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजां नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहेव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शोलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं ददत पद्मजास् तालोन्निद्रिकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपुटेर्
देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्षपतगोरगसिद्धसाध्या विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुरादिनाथः एष ते तनयः पूर्वा जन्मनि ब्राह्मणोत्तमः प्रतिगृहेर्वयो निन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटेर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजां नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहेव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शोलपाणौ देवाः प्रदोषसमये नु सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं ददत पद्मजास्तालोन्निद्रिकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपुटेर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्षपतगोरगसिद्धसाध्या विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुरादिनाथः एष ते तनयः पूर्वा जन्मनि ब्राह्मणोत्तमः प्रतिगृहेर्वयो निन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटेर्न पिबन्ति मूढास्
ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घृसरोजपूजां नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहेव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शोलपाणौ देवाः प्रदोषसमये नुभजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं ददत पद्मजास् तालोन्निद्रिकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपुटेर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्षपतगोरगसिद्धसाध्या विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुरादिनाथः एष ते तनयः पूर्वा जन्मनि ब्राह्मणोत्तमः प्रतिगृहेर्वयो निन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करं सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटेर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घृसरोजपूजां नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहेव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शोलपाणौ देवाः प्रदोषसमये नुभजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं ददत पद्मजास् तालोन्निद्रिकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपुटेर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्षपतगोरगसिद्धसाध्या विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुरादिनाथः
एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिगृहेर्वयो निन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटेर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजां नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहेव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शोलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं ददत पद्मजास्तालोन्निद्रिकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपुटेर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिम् गन्धर्वयक्षपतगोरगसिद्धसाध्या विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुरादिनाथः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिगृहेर्वयो निन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटेर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजां नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहेव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शोलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं ददत पद्मजास्
तालोन्निद्रिकरो रमा भगवती गेय प्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपुटेर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुरादिनाथः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिगृहेर्वयो निन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटेर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजां नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहेव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शोलपाणौ देवाः प्रदोषसमये नुभजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं ददत पद्मजास्तालोन्निद्रिकरो रमा भगवती गेय प्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपुटेर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुरादिनाथः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिगृहेर्वयो निन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे
येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजां नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहेव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शोलपाणौ देवाः प्रदोषसमये नुभजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं ददत पद्मजास् तालोन्निद्रिकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपुटेर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिम् गन्धर्वयक्षपतगोरगसिद्धसाध्या विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुरादिनाथः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिगृहेर्वयो निन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजां नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहेव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शोलपाणौ देवाः प्रदोषसमये नुभजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं ददत पद्मजास् तालोन्निद्रिकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपुटेर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिम् गन्धर्वयक्षपतगोरगसिद्धसाध्या विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः
तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुरादिनाथः। एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिगृहेर्वयो निन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत् कथां श्रुतिपुटेर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजां नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहेव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शोलपाणौ। देवाः प्रदोषसमये नु भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं ददत पद्मजास् तालोन्निद्रिकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपुटेर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिम्। गन्धर्वयक्षपतगोरगसिद्धसाध्या विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः। तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुरादिनाथः। एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिगृहेर्वयो निन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत् कथां श्रुतिपुटेर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजां नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहेव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शोलपाणौ। देवाः प्रदोषसमये नु भजन्ति सर्वे।
वाग्देवी धृतवल्लकी शतमखो वेणुं ददत पद्मजास् तालोन्निद्रिकरो रमा भगवती गेय प्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपुटेर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुरादिनाथः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिगृहेर्वयो निन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटेर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घृसरोजपूजां नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहेव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शोलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं ददत पद्मजास् तालोन्निद्रिकरो रमा भगवती गेय प्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपुटेर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुरादिनाथः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिगृहेर्वयो निन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा
येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटेर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घृसरोजपूजां नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहेव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शोलपाणौ देवाः प्रदोषसमये नुभजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं ददत पद्मजास् तालोन्निद्रिकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपुटेर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्षपतगोरगसिद्धसाध्या विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुरादिनाथः एष ते तनयः पूर्वा जन्मनि ब्राह्मणोत्तमः प्रतिगृहेर्वयो निन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणां यातु शङ्करं सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटेर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घृसरोजपूजां नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहेव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शोलपाणौ देवाः प्रदोषसमये नुभजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं ददत पद्मजास् तालोन्निद्रिकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपुटेर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्षपतगोरगसिद्धसाध्या विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव
पूज्योऽथ नान्ये हरिपदमजाद्याः तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुरादिनाथः एष ते तनयः पूर्वा जन्मनि ब्राह्मणोत्तमः प्रतिगृहेर्वयो निन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणं यातु शङ्करम्।